श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। द्वितीयः सर्गः। अथागमानामनकेन भूम्ना धर्मस्य पूर्णेन धनागमेन दिवौकसां दर्शयता विभूतिं देवी बबौदौ हृदलक्षणेन। शृङ्गारवीराद्भुतचित्ररूपं गर्भे त्रिलोकैकनिधिं वहन्त्याः परावरक्रीडितकर्बुराणि द्वेधा भवन्तौ हृदलक्षणानि। अशेषवेदैरधिगम्य भूम्ना सिद्धेन सिद्धैश्च निषेवितेन अमानुषी नूनमभूदयत्नात् कृष्णेन केनापि रसायनेन। शतह्रदा बन्धुरया स्वकान्त्या सञ्चारि जाम्बूनदबिम्बकल्पा त्रय्यन्तसिद्धेन रसायनेन कालेन बेजे कलदौतलक्ष्मीम्। मयूरपिञ्चद्युदिभिर्मयूकैः तत्कान्तिरन्तर्वसदस्त्रिदाम्नः श्यामा बहिर्मूलसिता बभासे मङ्गल्यरत्नाङ्कुरपालिकेव। काले बभासे वसुदेव पत्न्याः कर्पूरलिप्तेव कपोलशोभा शशिप्रभा सप्तमगर्भकान्तिः च्युतावसिश्चैव शनैरुदीर्णाम्। नवेन्दुनिष्यन्दनिभश्चकाशे वर्णः प्रतीकेषु मधुद्रवाङ्ग्याः अन्तस्थितेन प्रथमेन पुंसा प्रवर्तितं सत्त्वमिवावदातम्। करम्बिता किञ्चिदिव प्रसृप्तैः तेजोभिरन्तर्वसतस्त्रिधाम्नः मरीचिभिस्वैरभवत् प्रजानां मङ्गल्यरत्नाङ्कुरपालिकेव। तस्यासुदोल्लासजुषः कटाक्षाः संक्षुप्तदुग्धोदति सौम्यभासः जगत्त्रयी सौधविलेपनार्हां वितेनिरे वर्णसुधामपूर्वाम्। रक्षाविदौ राक्षसदानवानां कारागृहे कंसनियोगबाजां सम्पश्यमाना सकृदीक्षिता वा संक्षोभयामास मनांसि सैषा। भुक्ता पुरा येन वसुन्धरा सा स विश्वभोक्ता मम गर्भभूतः इति ध्रुवं सूचनमाचरन्ति तत्तादृशं नाटितकं तथा न। समाधिसुक्षेत्रकृषीवलानां सन्तोषसस्योदयमेघकान्त्या चकास तस्यास्तनचूचुकाभां गर्भद्विषागाढमिवानुलिप्ता। कस्तूरिका काम्यरुचिस्तदीया रम्या बभौ चूचुकरत्नकान्तिः तद्गर्भसन्दर्शनलोलुपानाम् अन्तर्दृशामञ्जनकल्पनेव। परावराणां प्रभवस्य पुंसः प्रकाशकत्वं प्रतिपद्यमानाम् अभावयन् भावितचेतसस्तां विद्यामयीं विश्वपितामहीं च। लिलेक विश्वानि जगन्त्यभिज्ञां लीलाहृते चित्रपटे यथार्हं प्रायः प्रजानां पतयः प्रतीताः यन्मातृकास्वेषु विधिष्व भूवन्। निराशिषां पद्धतिमाददानां नैश्रेयसीं नीतिमुपग्नयन्ति पुण्याशया पूर्वयुगप्ररोहम् इयेष देवी भुवने विधातुम्। अनाप्तपूर्वं किमपेक्षितं ते किं वोपदत्यामथवादुनेति वयस्यया भावविदानुयुक्ता न किञ्चिदित्येव जगादनाथा। अनादरे देवि सखी जनानां कथं न दूयेत दया तवेति उपह्वरे संलपिता मनोज्ञैः आलोकनैरुत्तरमाचचक्षे। अशेतसा काममजात निद्रा मातुं प्रवृत्तेव पदानि चक्रे अध्यास्तलोकानवदीरयन्ति भद्रासनं भावितपारमेश्च्या। परिक्रमप्रेक्षितभाषिताद्यैः अन्यादृशैराप्तविभावनीयैः मदोपपन्ना मदलालसा वां जितश्रमावेति जनैः शशङ्के। शेषेशयानां गरुडेन यान्तीं पद्मे निषन्नामधिरत्नपीठं हया
गजाननैराश्रितवन्दिकृत्याम् स्वामाकृतिम् स्वप्नदृशा ददर्श। अन्तःस्थितम् यस्य विभोरशेषम् जगन्निवासम् ददतीतमन्तः तदात्मनो विश्वमपश्यदन्तः तर्कादिकम् दादृशमद्भुतम् नः। सुरासुरादीश्वरमौलिगातात् विशीर्णजाम्बूनतवेत्र शृङ्गम् आलक्ष्य सन्तोषमलक्ष्यमन्यैः अनीकनेतारमवैक्षतारात्। त्रिलोकमाङ्गल्यनिधे स्त्रिवेद्याः सञ्जीवनम् वाचमुदीरयन्ति नियोगयोग्याननगप्रसादा नाकौकसाम् नामभिराजुहाव। यदृच्छया यादव धर्मपत्नी यामाह धर्मेषु परावरेषु अदृश्च पूर्वा परयापि वाचा प्रतिश्रुता नूनमभावितस्याः। क्रियामुपादित्सत विश्वगुप्त्या कृता पराधेऽपि कृपामकार्षीत् मुनीन्द्रवृत्त्या मुकरी भवन्ति मुक्तिक्षमां वक्तुमियेष विद्याम्। सतां चतुर्वर्गफलप्रसूतौ नारायणे गर्भगतेन ताङ्गी अभङ्गुरामुन्नतिमाश्रयन्ति सर्वस्य साधित्सत सर्वमेका। कृशोधरी कार्श्यमतीत्य काले केनापि धाम्ना कृतवृद्धियोगा परामभिज्ञाम् क्रमशः प्रपेदे ताराभिनन्द्या तनुरैन्दवीव। निगूढमन्तर्दददानिविष्टम् पद्मापरिष्कारमणिम् प्रभूतम् मध्येन तस्याः प्रचितेन काले मञ्जूषयारूप्य भुवा बभूवे। शनैः शनैस्तामुपचीयमानाम् दर्शान्तदीप्तामिव चन्द्रलोकम् अन्तस्थकृष्णामवलोकयन्तः चकृश्चकोरायितमात्मनेत्रैः। मयि स्थिते विश्वगुरौ महीयान् मा भूद्भुवो भारयितीव मत्वा सखीजनानामवलम्ब्य हस्तान् संचारलीलाम् शनकैश्चकार। मुकुन्दगर्भा मुकुरेषु देवी नापश्यतात्मानमवाप्तभूषा नातद्विषानन्दकदर्पणेन अतिदृशात् आत्मानमदृश्यमन्यैः। स्रजः प्रभूता न शशाक वोढुम् दूरे कथारत्न विभूषणानाम् भविष्यति शोणिभरापनोदे प्रत्यायनम् प्राथमिकम् तदासीत्। दिवौकसो देवकवंसलक्ष्मीम् विलोक्यताम् लोकनिदानगर्भाम् विभूतिमग्रे सरवेदवादाः व्याचक्युरस्या विविधप्रकाराम्। पतिः सस्त्वामपि तत्प्रभावात् अदुःखशीलाम् समये भवित्रीम् सुखैकतानामवलोक्य देवीम् स्वसम्पदम् सूचयतीति मेने। पितृत्वमासाध्य सुरासुराणाम् पितामहत्वम् प्रतिपत्स्यमानः अनन्तगर्भामवलोक्य देवीम् अतुष्य धन्येषु गदाभिलाषः। तापोपशान्तिम् जगताम् दिशन्ति सन्ध्यापरा साधु जनप्रतीक्ष्या तामीदृशीम् विश्वपितुः प्रसूतिम् संवेदयन्तीव समाजगाम। सुवर्णपीताम्बरवासिनी सा स्वधाम संशादित सूर्यदीप्तिः उपासनीया जगताम् बभासे मुरद्विषो मूर्तिरिव त्वदीया। प्रसक्तपातश्चरमाम्बुराशौ रक्तोरुबिम्बोरविरस्तशैलात् दिनान्तनागेन दृढप्रनुन्नम् मनश्शिला शृङ्गमिवाबभासे। निमज्जता वारिनिधौ सवित्रा को नाम जायेत करगृहीता तदेति सम्भावनयैव नूनम् दूरादुदक्षेऽपि कराग्रमुच्चैः। पुरत्प्रभाकेसरमर्कबिम्बम् ममज्ज सिन्धौ मकरन्दताम्रम् सन्ध्याकुमार्या गगनाम्बुराशेः क्रीडाहृतम् क्षिप्तमिवारविन्दम्। पनामणिप्रेक्ष्य करांशुबिम्बः सन्ध्यासुपर्णीमवलोक्य भीतः तापादिको वासरपन्नगेन्द्रः प्रायेण पातालबिलम् विशेष।
प्रदोषरागारुणसूर्यलक्षात् दिशा गजो तृप्त इवातिघोरः कालोपनीतं मधुना समेतम् अभुङ्क्तमन्ये कबलं पयोधिः तदा तमः प्रोषित चन्द्रसूर्ये दोषामुखे दूषित सर्वनेत्रम् वियोगिनां शोकमयस्य वह्नेः आशागतो धूम इवान्वभावि सतार पुष्पादृतपल्लव श्रीः प्रच्चायनीरन्ध्रतमः प्रतानां विश्वाभिनन्द्या ववृधे तदानीं वैहायसी कापि वसन्तवन्याम् अलक्ष्यतः श्यामलमन्तरिक्षं ताराभिरादर्शितमौक्तिकौगम् निवत्स्यतो विश्वपतेरवन्यां कालेन भृत्येन कृतं वितानम् अभृङ्गनाद प्रतिपन्न मौना निमेष बाजो नियतं वनस्ताः दूरं गते स्वामिनि पुष्करिण्यः तत्प्राप्तिलाभाय तपोवितेनुः निमीलितानां कमलोत्पलानां निष्पन्न सख्यैरिव चक्रवाकैः विमुक्त भोगैर्विदते विषन्नैः विबोधवेलावधिको विलापः तमिस्र नीलाम्बर संवृताङ्गी श्यामा बभौ किञ्चिदतीत्य सन्ध्यां प्राचीन शैले समयान्निगूढं समुद्यता चन्द्रमिवाविसर्तुम् निशाकरेण प्रतिपन्न सत्त्वा निक्षिप्त देहेव पयोधितल्पे जगत्समीक्ष्या जगती च कार्श्यं प्राची दिशा पाण्डरतामयासीत् तमः प्रसङ्गेन विमुच्यमाना गौरप्रभा गोत्रभिदाभिनन्द्या विदूतयारम्भ विशेष दृश्या प्राची दिशा भासत देवकीव अपत्यलाभं यदुवीरपत्न्यां महोदधौ मग्न समुत्थितेन तद्वंशमान्येन समीक्ष्य पूर्वं प्राप्तं प्रतीतेन पुरोदसेव श्वेलोपमे संतमसे निरस्ते सोमं सुधास्तोममिवोद्वमन्ति दुग्धोदवेलेव दुदोहलक्ष्मीम् आशामनोज्ञामरेन्द्रमान्याम् तमः समाक्रान्तिवशेन पूर्वं जज्ञे निमग्नैरिव भूतदात्र्यां ततस्तुषारां शुकरावगूढैः उत्तभ्यमानैरिव शैलशृङ्गैः दिशस्तदानीमवनीधराणां सकैरिकैः पारदपङ्कलेपैः चकाशिरे चन्द्रमसो मयूकैः पञ्चायुधस्येव शरैः प्रदीप्तैः समुन्नमन्ति कुटिलायतात्मा शशाङ्कलोकोदय दृश्यकोटिः वियोगि चेतोलवने प्रवीणा कामोद्यता काञ्चन शङ्कुलेव तमांसि दुर्वार बलस्य कालः प्रायो विलोप्तुं सहसा दिशां च मानांसि कामश्च मनस्विनीनां प्रायुङ्क्त शैद्यादिकमर्धचन्द्रम् करेण सङ्कोचित पुष्करेण मद प्रतिच्छन्द कलङ्कभूमा क्षिप्त्वा तमः शैवलमुन्ममज्ज मग्नो दिशा नाग इवेन्दुरब्धेः मदोदया ताम्रकपोलभासा शक्रस्य काश्चा शशिना चकाशे उदेयुषा व्यञ्जयितुं त्रिलोकीं नाथस्य सा नाभिरिवाम्बुजेन समीपतः सन्तमसाम्बुरेशेः बबार शङ्काकृतिरिन्दुबिम्बः पित्तोपरागादिव पीतिमानम् दोषाविलप्रोषित दृष्टिदत्तात् कृशोदरी लोचन कृष्ण लक्ष्मा रात्र्या समिद्धोदय राग इन्दुः कस्तूरिका कुङ्कुम चित्रितात्मा कर्पूर विन्यास इवान्वभावी प्रसादमन्तःकरणस्य दाता प्रत्यक्षयन् विश्वमिदं प्रकाशैः तमश्च रागं च विदूय चन्द्रः सम्मोदनं सत्त्वमिवोल्ललास निशाकरो वारिति निस्वनानां निष्पादकः कुन्दरुचिश्चकाशे उदेश्य तश्चक्रभृतो नियोगात् प्रादुर्भवन् प्रागिव पाञ्चजन्यः मृगेण निष्पन्न मृगाजिन श्रीः स्वपादविक्षेपमितान्तरिक्षः मुरद्विषो वामनमूर्तिपाजः पर्यायतामन्वगमच्च शाङ्कः
जिगाय शङ्काश्रित शैवलाभः चारुद्युतेश्चन्द्रमसः कलङ्कः उदीयमानस्य महोर्मियोगात् सामिच्युतं सागरमूलपङ्कम् उदेत्य तुङ्गादुदयाद्रिशृङ्गात् तमो गजानग्रकरेण निघ्नन् निशाकरस्तन्मदलेपलक्ष्मा सिताभिषुः सिंहदशामयासीत् निशीतलक्ष्म्या इव पुण्डरीकम् निर्वेश सिन्धोरिव पेणचक्रम् तमन्ववैक्षन्त विलासतन्त्राः तारामणीनामिव सूतिशुक्तिम् उदारतारागणबुद्बुदौग चन्द्रेण सम्पन्न सुधा प्रसूतिः अशेष दृश्यामधिगम्य लक्ष्मीः आलोकदुग्धोदधिराबभासे प्रकाशयन् विश्वमिदं यतावत् चन्द्रोदयोद्दीपित सौम्यतारः आसीन्निशीतो जगतः प्रभूतात् अन्तस्य दैवादिव दृश्चिलाभः विशोदिताद् विष्णुपदात् चरन्ति विश्वङ्मुखी सागरवृत्तिहेतोः तमोमयीं सूर्यसुतां निकीर्य ज्योत्स्नानदीशोऽनमपि व्यमुञ्चत् कलङ्कचित्रीकृतमिन्दुकण्डम् तमः समध्यासित सत्त्वकल्पम् अशुष्कशैवालमिवा बभासे सिद्धापघासैकतमर्ददृश्यम् स्वमत्यसम्पन्न विशुद्धधामा श्यामा च सा देवकनन्दनी च तमक्षिपन्त्यौ जगतां त्रयाणाम् अन्योन्यसंवादमिवान्वभूताम् शाकावकाशेषु कृतप्रवेशैः चन्द्रातपैराश्रितचारकृत्यैः हतावशिष्टानि तमांसि हन्तुम् स्थानम् तदाक्रान्तमरुग्यतेव पराकृतध्वान्तनिकाय पङ्कैः पर्याप्ततारागणपेण पुञ्जैः अशोभतद्ध्यौ रसमायुधस्य यशप्रवाहैरिव चन्द्रपादैः ददानयादिक्सरितां प्रसादं प्रसक्तहंसागमया स्वकान्त्या अपाकृतध्वान्तगणप्रवृत्त्या शरद्विषाचन्द्रिकया चकाशे कलावता कामविहारनाट्ये कालोचितं कल्पयतेव नर्म अमोघमायापलितं करण्यः प्रायो दिशां दीदितयः प्रयुक्ताः कदम्बमालाभिरदीतलास्यः कल्याणसम्भूतिरभूत् प्रजानां प्रियोदयस्पीतरुचोरजन्याः सन्तोषनिःश्वासनिवः समीरः प्रायेण हंसैरवधूतसङ्गा चारुस्मिता सम्भृतभृङ्गनादा सर्वोपभोग्ये समये प्रसोक्तम् कुमुद्वती कोकनदं जहास कलङ्कलक्षेण समैक्षिकाचित् कस्तूरिका पत्रविशेषकान्तिः सुधांशुबिम्बव्यपदेश दृश्ये मुग्धे रजन्यामुखपुण्डरीके तलेष्वेपन्तमहीरुहानां छायास्तदा मारुतकम्पितानां शशाङ्कसिंहेन तमोगजानां लूनाकृतीनामिव गात्रकण्डाः तमस्तरङ्गानवसादयन्त्या समेयुषी चन्द्रिकया महत्या श्यामा बभौ सान्द्रनवोत्पलश्रीः सुरस्रवन्ध्येव कलिन्दकन्या स्वविप्रयोगव्यसनान्निपीतं भृङ्गापदेशेन कुमुद्वतीभिः सुधाभिराप्लाव्य करस्थिताभिः प्रच्यावयामास विषं सुधांशुः चकाशिरे पत्रकला समृद्ध्या व्योमोपमे वारिणिकैरवाणि कलङ्कदृश्य भ्रमराणि काले स्वनाथ साधर्म्यमुपागतानि सरिन्मुखोपाहृतमम्बुराशिः पीत्वेव तोयं मधुजातहर्षः चकार चन्द्र प्रतिबिम्बितानां करग्रहैकामपि रासलीलाम् प्रसादबाजोरुभयोरभूताम् उभावनिर्धार्यमितो विशेषौ नभस्तले शीतरुचिः सतारे सकैरवेतत् प्रतिमा च तोये नभस्तुषारांशुमयूकयोगात् तमिश्रया मोक्षमविन्दतेव अदृश्यतस्तत्त्वविदो निशायां
अन्तर्मुखं चित्तमिवात्मयोगात् सहोदिता चन्द्रमसा बभासे ज्योत्स्नापयोदेरुपजातरागा तदा तने सञ्जननेऽपि सौरेः सहायिनी सागरसम्भवेव प्रबुद्धतारा कुमुदाब्धिचन्द्रे निद्राणनिःशेष जने निशीते सतादृशो देवपतेः प्रसूतिं पुष्यन् बभौ पुण्यतमो मुहूर्तः भागेन पूर्वेण तमोमयेन प्रकाशपूर्णेन च पश्चिमेन तदा निशीतः स सतां प्रसत्यै संसारमुक्त्योरिव सन्धिरासीत् प्रागेव जातेन सितेन दाम्ना मध्योपलक्ष्येन च माधवेन प्रकाम पुण्या वसुदेव पत्न्या सम्पन्न साम्येव निशा बभासे सह प्रतिच्छन्द शशाङ्कभेदैः सरस्वतां ताण्डविनस्तरङ्गाः अवेक्ष शौरेरवतारवेलां सन्तोषनिघ्ना इव सम्प्रणेदुः अवादितोदीरितवाद्यघोषं दिशाभिराम्रेडित दिव्यगीतं सतामुपस्थापित सत्त्वलास्यं सङ्गीतमङ्गल्यमभूत्तदानीम् प्रदीपितैः कंसगृहेषु दीपैः तापैश्च भावेषु तपोदनानाम् अलभ्यत क्षिप्रमलब्धभङ्गैः अहेतुनिर्वाणदशानुभूतिः अजस्वजन्मार्हतयानुमेने यामश्चमीं यादव भावमिच्छन् द्वितीयया भावितयोगनेद्रा सा भूतदानीं प्रथमातिथीनाम् अतसितरुचिलग्ने सिद्धपञ्चग्रहोच्चे व्यजनयतनगानां वैजयन्त्यां जयन्त्यां निखिलभुवनपद्मक्लेशनिद्रापनोत्यै दिनकरमनपायं देवकी पूर्वसन्ध्या अवतरति मुकुन्दे सम्पदामेकगन्धे सुरभितहरिदन्तां स्वादुमाद्वीकदिग्धाम् अभजत वसुदेवस्थानमानन्दनिघ्नैः अमरमिथुनहस्तैराहितां पुष्पवृष्टिम् इति श्री कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु यादवाभ्युदये महाकाव्ये श्रीकृष्णावतारवर्णनं नाम द्वितीयः सर्गः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।